शुक्रं वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य दुरदवक्त्राद्यः पारिषद्यः परः शतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तिः पौत्रमकर्मसं पराशरात्मजं वन्दे सुखतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मनशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। श्रीयुधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कमर्चन्तः प्राप्नुयुर्मानवः शुभम्। को धर्म सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यंश्च जजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चन्नरः सदा। परमं जो महत्तेजः परमं जो महत्तपः परमं जो महद्ब्रह्म परमं जः परायणं। पवित्राणं पवित्रं जो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां जोऽप्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादिजुगागमे यस्मिंश्च प्रलयं जानति पुनरेव जुगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्ठुप् तथा देवो भगवान् देवकीसुतः। अमृतं शुद्धभो बीजं सत्यदेवकीनन्दनः त्रिशामाहृदयं तस्य शान्त्यर्थे विनियोज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अथ न्यासः ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः। श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतं शुद्भवो भानुरिति बीजं देवकीनन्दनः षष्ठेति शक्तिः उद्धवख्यो भणो देव इति परमो मन्त्रः। शङ्खभृन्नन्दकी चक्रीति कीलकं सार्ङ्गधन्माङ्गदाधर इत्यस्त्रं रथाङ्गपाणिरक्षोभ्य इति नेत्रं त्रिशामासमगः सामीति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम्। श्रीमहाविष्णुप्रीत्यर्थे श्रीविष्णुसहस्रनामस्तोत्रपाठे विनियोगः। अथ करन्यासः ॐ
विश्वादिसिंहान्तं नाम शतद्वयम् अङ्गुष्ठाभ्यां नमः। ॐ सन्दताद्यनयान्तं नाम शतद्वयं तर्जनीभ्यां स्वाहा। ॐ वीरादिशीवन्तं नाम शतद्वयं मध्यमाभ्यां वषट्। ॐ श्रीवत्सवक्षादिसुवर्णबिन्वन्तं नाम शतद्वयम् अनामिकाभ्यां हुम्। ॐ अक्षोभ्यादिसर्वप्रहरणायुधान्तं नाम शतद्वयं करतलकरपृष्ठाभ्यां फट्। अथ अङ्गन्यासः। ॐ विश्वादिसिंहान्तं नाम शतद्वयं हृदयाय नमः। ॐ सन्ध्यतद्यनयान्तं नाम शतद्वयं शिरसे स्वाहा। ॐ वीरादिशीवान्तं नाम शतद्वयं शिखायै वषट्। ॐ श्रीवत्सवक्षादिसुवर्णबिन्वन्तं नाम शतद्वयं कवचाय हुम्। ॐ अक्षोभ्यादिसर्वप्रहरणायुधान्तं नाम शतद्वयं करतलकरपृष्ठाभ्यां अस्त्राय फट्। अथ ध्यानम्। क्षीरोदन्नत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालात्कृत्कासनस्तः स्फटिकमणिनिभैर्मौक्तिकैर्मण्डितन्दः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनरिनगदाशङ्खपाणिर्मुकुन्दः भूपादोजस्य नाभिर्व्यदसुरनिरश्चन्दसूर्यो च नेत्रे कर्णावासाशिरोद्योर्मुखमपि दहनोजस्य वासोऽयमब्धे अन्तस्थं यस्य विश्वं सुरनरखगो भोगिगन्धर्वदैत्यैः चित्रं रमदम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकोशेयवासं सेवच्छाङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताख्यं विष्णुं वन्दे सर्वलोकैकनाथम्। नमः समस्तभूतानामादिभूताय बुद्भृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे शशाङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्तरशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताख्यमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ नमो भगवते वासुदेवाय। ॐ अथ श्रीविष्णुसहस्रनाममन्त्रः। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षत्रज्ञोऽक्षर एव च जोगो जोगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवं स्थाणुर्भूताद्यर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्करक्षो महाश्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुष्टष्टास्तविष्टः स्तविरो ध्रुवः अग्राह्यः शश्वतो कृष्णो लोहिताख्यः पतर्दनः
प्रभूतस्त्रिककुद्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्।